Thank you so much. And now we are preparing ourselves to do the Sankalpa.
and we'll start the hour. And Gopika, can you please be seated there, and the hour will start. Those of us, I think Pratima ji was supposed to be here and she'd be talking about what Gotra is, what a Nakshatra is, and what a Rashi is. In the Vedic tradition, when we are born, the constellation, the stars at our birth time is what is called the Nakshatra. And we use the Nakshatra for doing our Sankalpa because that is more directly connected to us. So in our date of birth, it's like a social security number for us in this country. So it connects us to our very inner self through the Nakshatra. And every time when we do a prayer, we do a Sankalpa. In the Sankalpa, we talk about our lineage, talk about ourselves connected to the stars, and the stars are connected to the Rashi. Rashi is again the various signs which we follow. So that's what we do. But if you don't know, and if you want to know your star, your Nakshatra or Rashi, I can be there after as the program is going on, and I can get that done because now the software is all available to get every information. You know, technology is so well versed now. So we could do that if you want it. It's not a must. So we are just about to start the Homa, and I'm sure all of you are aware what a fire ceremony is, what a Homa is, and followed by that we'll have the other activities. Thank you so much. Today is Sakshi Tritiya, so she's getting this. Timeless, genderless. And so this homa, this puja, this gathering is about the sacredness of every single one of us and our prayers extending without any end to everywhere they touch. And with that endless love, we will come together in this homa. जीवनं च दिशो दिशा दीपं प्रज्वाल्य अलङ्कृत्य सर्वोपचारार्थे प्रार्थना नमस्काराः समर्पयामि। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। देवी नारायणि नमोऽस्तुते। करो प्रक्षाल्य आचम्य केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः। हस्तं प्रक्षाल्य विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः। उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्मसमारभे। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ओमापो ज्योतिर्सोमृतं ब्रह्मभूर्भुवः सुवरो। परमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं
शुभाभ्यां शुभे शोभने मंगले मुहूर्ते अत्र पृथिव्यां क्रौञ्चद्वीपे रमणकवर्षे ऐन्द्रखण्डे मेरोः अधोभागे अट्लाण्टिक् पसिफिक् सागराभ्यां मध्यप्रदेशे राखीपिलेकिनपर्वतयोर्मध्यदेशे प्रशान्तसागरे हत्खण्डे समीपे सर्वमङ्गलश्री शनेश्वरस्वामी देवालये समस्तदेवता ब्राह्मण हरिहर गुरुचरण सन्निधौ ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमोपादेऽस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन स्वस्तिश्री पराभवनाम संवत्सरे उत्तरायणे वसन्तऋतौ वैशाखमासे शुक्लपक्षे अक्षयतृतीयायां भानुवासरे शुभवासरे कृत्तिका नक्षत्रे शुभयोगे शुभकरणा एवं गुणविशेषण विशिष्टायां शुभतिथौ परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं श्रीमान् श्रीमतः दत्तात्रेय गोत्रोद्भवस्य पूर्वपुण्य नक्षत्रे सिंहराशौ जातस्य श्रीमान् श्रीधरनामधेयस्य धर्मपत्न्या स्वाति नक्षत्रे तुलाराशौ जाताय रूपल्या देवीनामधेयाय सपुत्रस्य श्रवणा नक्षत्रे मकरराशौ जातस्य विष्णुदत्तनामधेयस्य धर्मपत्न्यां पुरुषीर्षा नक्षत्रे वृषभराशौ जाताय इवानामधेयाय यजमानस्य माधोजित्रा नक्षत्रे तुलाराशौ जाताय राजेश्वरनामधेयाय सह कुटुम्बस्य क्षेमस्थैर्यवीर्यधैर्यभय आयुरारोग्याश्रैश्वर्यावृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं दीर्घायुर् विपुल धन धान्य हिरण्यरत्नाद अविच्छिन्न संतता वृद्धि स्थिर लक्ष्मी कीर्तिलाभ शत्रु पराजय सिद्धिद्वार सदभीष्ट फल सिद्ध्यर्थं समस्त प्रपंच शांति सिद्ध्यर्थं लोक कल्याण सिद्ध्यर्थं यदाशक्ति श्री महागणाधिपति पूर्वक आदित्यादि नवग्रह हवनाख्यं कर्म करिष्ये अपौपस्पृश्य Can we all come forward and have something? Once we are seated there, let's speak to Sunita ji. अच्युताय नमः अनन्ताय नमः अच्युतानन्द गोविन्दाय नमः करो प्रक्षाल्य ओम केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमः पूर्वोक्तेवं गुणविशेषण विशिष्टायां शुभतिथौ श्रीमान् श्रीमतः गोत्रस्य शुभगोत्रस्य How many of you know the nakshatra? Me. Okay, just say your nakshatra. Others पुनर्वसु नक्षत्रे मिथुन राशौ जातस्य सुनीता नाम्याः सुनीता नामधेयायाः कश्यप गोत्रस्य कृत्तिका नक्षत्रे मेषराशौ जातस्य सुनीता नामधेयाया सह कुटुम्बस्य श्रीमान् शिवधर गोत्रस्य भारद्वाज गोत्रोद्भवस्य पूर्वफल्गुणे नक्षत्रे सिंहराशौ जातस्य मधुसूदन नामधेयस्य धर्मपत्नी अनुराधा नक्षत्रे वृश्चिक राशौ जातस्य हसन् नामधेयस्य सह कुटुम्बस्य कश्यप
गोत्रोद्भवस्य शतविषाणक्षत्रे कुम्भराशिजातस्य आदित्यनामधेयस्य सह कुटुम्बस्य कश्यपगोत्रस्य भारद्वाजगोत्रस्य फैमिली फैमिलीनामधेयस्य सह कुटुम्बस्य श्रीमान् शिवतः गोत्रस्य कश्यपगोत्रस्य कॉटन गोत्रस्य परवीन्द्र नामधेयस्य सह कुटुम्बस्य शुभगोत्रस्य विष्णुनामधेयाय कौशिकस्य गोत्रस्य विशाखनक्षत्रे वृश्चिकराशिजातस्य सह कुटुम्बस्य शुभगोत्रस्य ईश्वरनामधेयस्य सह कुटुम्बस्य शुभगोत्रस्य दाक्षायणीनामधेयाय सह कुटुम्बस्य शुभगोत्रस्य हेब्रल्नामधेयस्य सह कुटुम्बस्य कश्यपगोत्रस्य वत्सगोत्रस्य सहदेवनामधेयस्य सह कुटुम्बस्य ओमिनामधेयाय शिवगोत्रस्य अवन्तिकानामधेयाय सह कुटुम्बस्य शुभगोत्रस्य बृन्दानामधेयाय सह कुटुम्बस्य पामोलगोत्रस्य श्रीनिवासरेड्डिनामधेयस्य सह कुटुम्बस्य शुभगोत्रस्य लव्यानामधेयाय सह कुटुम्बस्य अस्माकं सह कुटुम्बानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य सिद्ध्यर्थं मम धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं समस्त प्रपंच शांति सिद्ध्यर्थं लोक कल्याण सिद्ध्यर्थं अद्य अक्षय तृतीय पर्वदिनादि आचन्द्रार्कं सर्वशान्त्यर्थं संकल्पित महागणाधिपति नवग्रह हवन कर्म करिष्ये अपौपस्पृश्य Welcome to your room. Thank you. Wash. आदौ निर्विघ्नेन विजयसिद्ध्यर्थं श्रीमहागणाधिपति पूजां करिष्ये कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रितः मूले तत्र स्थितो ब्रह्मामध्ये मातृगणाः स्मृताः उच्छोपसागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोदे यजुर्वेदः सामवेदोऽख्यगर्वरः अङ्गैः सुतैकसाकलं गङ्गलत्रयमाध्यायामि गाण्डमर्पयामि आवायुः वा साधिनौ वा संभवौ